नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अद्यहं सर्वान् नमस्करोमि। मम अध्यापनस्य अयं चतुर्थः दिवसः। अद्य अस्मिन् व्याख्याने भवतां सर्वेषां विदुषां संस्कृतभागिनाम् अहं स्वागतं करोमि। यद्यपि लघुशब्देन्दुशेखरस्य मौलिकं व्याख्यानम् अस्माभिः अनुष्ठीयते, इदं व्याख्यानं संस्कृतेन अस्माभिः क्रियते। यदि केषाञ्चित् विदुषां कश्चन सन्देहः किमपि काठिन्यं भवेत् तदा अवश्यं राष्ट्रभाषयापि ते प्रश्नं प्रष्टुं प्रभवन्ति। तद्भाषयापि अहं तावत् कारयिष्यामि येन सर्वेषां सौविध्यं भवेत्। तथापि यतोहि अस्माकम् अनुष्ठानमिदं संस्कृतेन संकल्पितम्, अतएव संस्कृतम् आश्रित्य अनुष्ठानमिदं क्रियते। अद्य संस्कृतभारतस्य लाइव पटलस्य संचालकाः मदनमोहनशर्माणः झामहाभागाः सर्वथा धन्यवादार्हाः। यैः स्वकीयं जीवनं संस्कृताय समर्पितं, संस्कृतस्य कृते एव तैः सर्वं सञ्चाल्यते, अनुष्ठीयते, क्रियते च इति अस्माकं सर्वेषां संस्कृतविदुषां परम्परागतशास्त्रसंरक्षणकटिबद्धानां सौभाग्यमस्ति। अतः पुनः प्रसङ्गमनुसरामः। सावधानेन सर्वेपि भवन्तः विद्वांसः शृण्वन्तु। ह्यः अस्माभिः प्राचीनमतं निरूपितं। प्राचीनवैयाकरणानां भट्टोजीदीक्षितप्रभृतीनां प्रातिपदिकार्थविषये लिङ्गमात्राद्याधिक्ये परिमाणमात्रे वचनमात्रे एतत् सर्वम् आश्रित्य प्राचीनवैयाकरणानां यत्किमपि मतं विवेचनम् आसीत् तत्सर्वं मया स्वबुद्ध्या स्वसङ्कल्पेन स्वसामर्थ्येन च तावत् भवतां पुरतः उपस्थापितम्। अद्य लघुशब्देन्दुशेखरे शेखरकारः नागेशभट्टः सः स्वकीयं मतम् अद्य उपस्थापयितुं तावत् उपक्रमते। नागेशस्य प्रातिपदिकार्थविषये कीदृशं मतमस्ति, लिङ्गाधिक्यविषये कीदृशं विवेचनं नागेशस्य, किञ्च परिमाणमात्रे प्रथमा इत्येतस्मिन् विषयेपि कीदृशं विवेचनं, मात्रग्रहणस्य किं प्रयोजनम्, एतत् सर्वं नागेशः क्रमेण इदं सूत्रं तावद् व्याचष्टे। तर्हि नागेशः कथयति स्वकीये ग्रन्थे लघुशब्देन्दुशेखरे प्राचीनमतं निरूप्य परे तु अत्र परे तु इति शब्देन नागेशः स्वीयं मतम् उपस्थापयति। ह्यः एव अस्माभिरुक्तं यत् परे तु केचित्तु इत्यादि शब्देन यत्र कुत्रापि नागेशग्रन्थे मिलति तत् केचित्तु इत्यस्यापि स्वमतं, परे तु इत्यस्यापि स्वमतम् इति नागेशाभिप्रायं नागेशतात्पर्यमेव अस्माभिः गृह्यते। अतः शेखरग्रन्थे नागेशभट्टेन लिखितं परे तु अत्र सूत्रे प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्तः निमित्ततदाश्रयश्च इति शेखरग्रन्थे नागेशेन उक्तं। परे तु अत्र सूत्रे, परे तु शेखरकाराः अत्र सूत्रे प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यस्मिन् सूत्रे प्रातिपदिकार्थपदेन पारिभाषिकः प्रातिपदिकार्थः गृहीतव्यः इति सत्यम्। दीक्षितोपि पारिभाषिकं प्रातिपदिकार्थम् अङ्गीकरोति सत्यं। नागेशोपि पारिभाषिकमत्र सूत्रे प्रातिपदिकार्थम् अङ्गीकरोति सत्यं।
किंतु सच पारिभाषिक प्रातिपदिकार्थः उभयोः आचार्योर्मध्ये भिन्नः भिन्नः। दीक्षित मते प्रातिपदिकार्थः भिन्नः, नागेश मते प्रातिपदिकार्थः भिन्नः। दीक्षितात् प्रागपि जे आचार्याः बभूवुः यथा प्रक्रियाकौमुदीकाराः रामचंद्राचार्याः तेषामपि मतं प्रातिपदिकार्थविषये भिन्नं वर्तते। तैरुक्तं प्रातिपदिकार्थपदेन किं ग्राह्यम् इति जिज्ञासायां प्रक्रियाकौमुदीकारैः उक्तं प्रातिपदिकार्थः सत्ता। तदनन्तरं दीक्षितः आगतः कैयटमाधारीकृत्य दीक्षित मते दीक्षितः किं तावत् वाञ्छति प्रातिपदिकार्थपदेन तदा उक्तं नीतोपस्थितः प्रातिपदिकार्थः। दीक्षितानन्तरम् उत्तरकाले नागेशभट्टः महान् वैयाकरणः आगच्छति। सः इदानीं किं स्वीकरोति सोऽपि कथयति अत्र सूत्रे पारिभाषिक प्रातिपदिकार्थपदेन न केवलं तत्र नीतोपस्थितः प्रातिपदिकार्थः इति न गृहीतव्यः। किं गृहीतव्यः प्रवृत्तिनिमित्तः तदाश्रयश्च इति अत्र सूत्रे प्रातिपदिकार्थपदेन तावद् गृहीतव्यः। विचारयन्तु। प्राचीनानां मते प्रातिपदिकार्थपदेन नीतोपस्थितः इति अर्थः प्राचीनैः अंगीकृतः। तत्र बीजं किमासीत्? तत्र बीजं कैयटमतमासीत्, किंच लिंगग्रहणमासीत्। यदि प्रातिपदिकार्थपदेन सामान्यं प्रातिपदिकार्थः स्वार्थः द्रव्यं लिंगं संख्याकारकम् एवं भूतः प्रसिद्धः प्रातिपदिकपदजन्य शक्तिविषयीभूतः कश्चन एवं भूतः प्रसिद्धः सर्वत्र प्रथितः प्रातिपदिकार्थस्माभिः अंगीक्रियते तदा लिंगग्रहणस्य वैयर्थ्यं दीक्षितेन उपस्थापितं लिंगस्य प्रातिपदिकार्थे कुक्षिप्रविष्टत्वात् तमेव मतमाधारीकृत्य। अर्थात यदि प्रातिपदिकार्थपदेन प्रातिपदिकपदजन्य शक्ति विषयत्वं प्रातिपदिकार्थत्वं केषु अर्थेषु प्रातिपदिकपदनिष्ठ शक्ति विषयता स्वार्थ द्रव्य लिंग संख्याकारक इति पंचसु अर्थेषु यदि एवं भूतः अर्थः अंगीक्रियते तदा नागेशः कथयति मन्मतेपि यदि पंचकं प्रातिपदिकार्थः अंगीक्रियते तदा मन्मतेपि लिंगग्रहणस्य वैयर्थ्यम्। अतः यथा लिंगग्रहण सामर्थ्यात् प्राचीनैः नीतोपस्थितः प्रातिपदिकार्थः अंगीकृतः तथैव लिंगग्रहण सामर्थ्यात् मयापि प्रवृत्तिनिमित्तः तदाश्रयश्च अस्माभिः प्रातिपदिकार्थपदेन अंगीक्रियते। प्रमाणम् उभयत्र एकमेव। दीक्षितोपि लिंगग्रहण सामर्थ्यात् पारिभाषिक प्रातिपदिकार्थः अंगीकृतः, नागेशोपि लिंगग्रहण सामर्थ्यात् पारिभाषिकः प्रातिपदिकार्थः अंगीकृतः। उभयत्र प्रमाणम् एकमेव लिंगग्रहणम्। अतः लिंगग्रहण सामर्थ्यात् तादृशः प्रातिपदिकार्थः गृहीतव्यः। तत्र कैयटेन यदुक्तं तस्यैव विवरणं नागेशः एवं भूतं करोति। कैयटेन केवलम् एकं वाक्यमुक्तं यमर्थं प्रातिपदिकं न व्यभिचरति असौ प्रातिपदिकार्थः तस्य विवरणम् उद्योतटीकायां नागेशः कीदृशं करोति। अन्वयव्यतिरेकाभ्यां यस्य प्रातिपदिकस्य यो अर्थः अवधारितः स असौ अर्थः प्रातिपदिकार्थः तस्य कैयटस्य एतादृशं विवरणम् अन्वयव्यतिरेकाभ्याम् अन्वयव्यतिरेकद्वारा यस्य प्रातिपदिकस्य यो अर्थः अवधारितः तर्हि अन्वयव्यतिरेकेण लिंगस्य प्रातिपदिकार्थत्वं नागेशः कथयति न सिद्धं। यतो हि तटशब्दस्य उच्चारिते लिंगं तावद् अवधारितो न भवति। यदि तटशब्दस्य उच्चारणं तदा त्रिषु सर्वत्रापि लिंगत्रयस्य यौगपद्येन बोधः आवश्यकः, सः बोधः न भवति। अतएव नागेशः कथयति लिंगग्रहण सामर्थ्येन तादृश प्रातिपदिकार्थः गृहीतव्यः यस्मिन् प्रातिपदिकार्थे लिंगग्रहणस्य प्रवेशः न स्यात्। यदि जम आश्रित प्रातिपदिकार्थः गृहीतः तस्मिन् प्रातिपदिकार्थे तस्यापि पुनर्प्रवेशः स्यात् तदा दोषः भवति। जस्य वैयर्थ्यम् आश्रित्य ज्ञापनं क्रियते तद् वैयर्थ्यभूतं व्यर्थभूतं पदं तत्र प्रविष्टं चेत् तदा वैयर्थ्योपपादनं ज्ञापनोपपादनं समीचीनं न भवति इति सर्वं मनसि कृत्य नागेशेन कैयटग्रन्थस्य व्याख्यानं कृतम्। यम अर्थम प्रातिपदिकं न व्यभिचरति इत्यस्य व्याख्यानं नागेशेन कृतम्।
अन्वय व्यतिरेकाभ्याम यह अर्थः प्रातिपदिकस्य अवधारितः। तो अन्वय व्यतिरेकाभ्याम सर्वत्र घटादि प्रातिपदिकस्य घट घटत्व एवमेव अर्थः अवधारितः। घटः घटत्वञ्च कृष्णादि शब्दानां कृष्ण कृष्णत्व तस् एवमेव अर्थः तावत् प्रातिपदिकार्थ पदेन अवधारितः अन्य व्यतिरेकाभ्याम। न कृष्ण कृष्णत्वं न घट घटत्वं कदाचिदपि न तावद् व्यभिचरति, किंतु लिंगम क्वचित् भवति क्वचित् न भवति। अतः लिंगस्य सर्वथा प्रातिपदिकार्थे त्यागः नागेशेन कृतः। यतो हि लिंगग्रहण सामर्थ्यात् तावद् वैयर्थ्यमाग एतादृश प्रातिपदिकार्थः अंगीकृतः। अतएव नागेश भट्टः कथयति लिंगग्रहण सामर्थ्यात् अत्र सूत्रे प्रातिपदिकार्थ शब्देन प्रवृत्ति निमित्त तदाश्रयः अंगीकर्तव्यः। प्रवृत्ति निमित्त तदाश्रयः यदा अंगीक्रियते तदा कृष्णः श्रीः ज्ञानम् इति प्रातिपदिकस्य उदाहरणानि न भवन्ति नागेशमते। यतो हि कृष्णत्वं प्रवृत्ति निमित्तं तदाश्रयः कृष्ण पदार्थः। तर्हि प्रवृत्ति निमित्त तदाश्रयातिरिक्तस्य पुंस्त्वादेः मात्रग्रहणेन व्यावृत्तिर्भविष्यति। तत्र पुंस्त्वादेः आधिक्यस्य सत्वेन तत्र प्रातिपदिकार्थ मात्रे प्रथमा न भविष्यति। अतः कृष्णः श्रीः इत्यादि सर्वाण्यपि उदाहरणानि लिंगाधिक्यस्य तटः तटी तटम कृष्णः श्री ज्ञानम नियतलिंगाः अनियतलिंगकाः सर्वाण्यपि उदाहरणानि लिंगाधिक्यस्य भवन्ति इति नागेशाभिप्रायः। तर्हि इदानीं वाक्यं द्रष्टव्यं यत्र नागेशः कथयति यत् अत्र सूत्रे प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्तं तदाश्रयः इति वाक्यं। पुनश्चाग्रे कथयति स च मुख्यः इव आरोपित तदाश्रयोऽपि। इयं पंक्तिः आगच्छति। सच इति प्रवृत्तिनिमित्त तदाश्रयः। प्रवृत्तिनिमित्त तदाश्रयः मुख्यः इव आरोपित तदाश्रयोऽपि। यथा प्रवृत्तिनिमित्त तदाश्रयः मुख्यस्थले मुख्यः अंगीक्रियते, अनारोपितः प्रवृत्तिनिमित्त विशिष्टः कश्चन पदार्थः यथा अंगीक्रियते। यथा घटरूपे आश्रये घटत्वम अनारोपितं प्रवृत्ति निमित्तम, अतः घटत्वम अनारोपितत्वेन मुख्यम। अतः मुख्यम यत् घटत्वरूपं प्रवृत्ति निमित्तं तदाश्रयश्च यः घटः यथा अंगीक्रियते तथा आरोपित प्रवृत्ति निमित्त विशिष्टः कश्चित् पदार्थोऽपि अंगीक्रियते। आरोपित प्रवृत्ति निमित्त विशिष्टः पदार्थः सोपि आश्रय पदेन गृहीतव्यः। आरोपितं यत् प्रवृत्ति निमित्तं तदाश्रयः अपि प्रवृत्ति निमित्त आश्रय पदेन गृहीतव्यः इति प्रातिपदिकार्थ पदेन गृहीतव्यः। अतएव तत्रापि लाक्षणिक स्थलेपि प्रथमा सिद्धा अग्रे वदति नागेशभट्टः। सः कथयति आरोप मुख्यः इव यथा घटादिषु कृष्णादिषु उच्चैः नीचैः इत्यादिषु स्थले सर्वत्र अनारोपित प्रवृत्ति निमित्त आश्रयः भवति प्रातिपदिकार्थः, तथा आरोपितः आरोपितं प्रवृत्ति निमित्त तदाश्रयोऽपि प्रातिपदिकार्थः। तस्मात् तत्र प्रवृत्ति निमित्त तदाश्रयो द्विविधः। आरोपित प्रवृत्ति निमित्त तदाश्रयः, अनारोपित प्रवृत्ति निमित्त तदाश्रयश्च। अनारोपित प्रवृत्ति निमित्त तदाश्रयस्य प्रातिपदिकार्थस्य उदाहरणानि उच्चैः नीचैः स्त्री नपुंसकम पुमान् इत्यादि। आरोपित प्रवृत्ति निमित्त तदाश्रयस्य किम् उदाहरणं? यथा अनारोपित प्रवृत्ति निमित्त तदाश्रयस्य उदाहरणम् उच्चैः नीचैः एवंच स्त्री नपुंसकम पुमान् एवं भूतानि अनारोपित मुख्य प्रवृत्ति निमित्त तदाश्रयस्य उदाहरणानि। तर्हि आरोपित प्रवृत्ति निमित्त तदाश्रयस्य उदाहरणं किम् इति जिज्ञासायां नागेशः कथयति गोपी। अतएव अग्रे लिखति अतएव गोपी इत्यादौ स्वादि प्रकृतेः लाक्षणिकत्वेपि न दोषः। अतएव गोपी इत्यादौ स्वादि प्रकृतेः लाक्षणिकत्वेपि। गोपी इत्यत्र गोपीति सुप्रत्ययस्य प्रकृतिः। तर्हि स्वादि प्रत्ययस्य प्रकृतिः या गोपी वर्तते तस्य गोपीति शब्दस्य लाक्षणिकत्वेपि न क्षतिः। अर्थात तत्रापि
आरोपित प्रवृत्ति निमित्त तदाश्रयम गृहीत्वा प्रथमास्माभिः क्रियते। तर्हि आरोपित प्रवृत्ति निमित्त तदाश्रयस्य तत्र अवसरः कथम् आगच्छति गोपीति भवन्तः शृण्वन्तु। गोप शब्दात् रूपद्वयं सिद्ध्यति। एकत्र गोपा अन्यत्र च गोपी। तर्हि गोप शब्देन क्वचित् टाप भवति, क्वचित् गीस् भवति। टाप प्रत्यये गोपा सिद्ध्यति, गीस् प्रत्यये गोपी सिद्ध्यति। तर्हि किं बीजं कुत्र गीस् प्रत्ययो भविष्यति, कुत्र तच टाप प्रत्ययो भविष्यति। कस्यां परिस्थितौ गोपा इति रूपं, कस्यां च स्थितौ गोपी इति रूपम् इति विवेकः इति भेदः अवश्यं विचारणीयः। तदा कथयति यत्र गोपालन कर्तृत्व विशिष्टः कश्चित् पदार्थः काचित् व्यक्तिः तत्र गाम् अवश्यं पालयति, तस्य धर्मः। तस्मिन् द्रव्ये गोपालन कर्तृत्वं भवितुमर्हति। कश्चन आभीरः गां पालयति, गोपालन कर्तृत्वं तत्र वर्तते, तत्र गोपालन कर्तृत्वं अनारोपितम्। अनारोपित गोपालन कर्तृत्व विशिष्टः कश्चन आभीरः, कश्चन अहीरः, कश्चन जनः, तादृशं द्रव्यभूतम् अर्थमाश्रित्य यः गोपशब्दः प्रवर्तते तस्मात् गोपशब्दात् स्त्रीत्व विवक्षायां टाप भवति, तदा सिद्धं रूपं गोपा इति। यदि स्त्रीत्वस्य गोपस्य स्त्री यः कश्चित् जनः गां वास्तविकं पालयति तस्य पुरुषस्य इदं कर्म तस्मिन् जने गोपालन कर्तृत्वं वास्तविकं तादृशं गोपालन कर्तृत्व रूप प्रवृत्ति निमित्तं तदाश्रयः यः गोपपदार्थः तादृश प्रातिपदिकार्थम् आश्रित्य तत्र प्रथमा भवति। तस्य स्त्री इति विवक्षायां टापि सति गोपा इति रूपं भवति। यथा अजस्य स्त्री अजा तथा या स्त्रीत्व विशिष्टः स्त्रीत्व विवक्षायां अजा तदा स्त्रीत्व स्त्रीत्व विवक्षायां गोपा इति। अज शब्दात् स्त्रीत्वे विवक्षिते अजा भवति, गोप शब्दात् स्त्रीत्वे विवक्षे टाप भवति, गोपा इति रूपं भवति। किन्तु गोपी कुत्र भवति तदा सूत्रमिदानीम् अस्मर्तव्यं। पुंयोगादाख्यायां सूत्रमस्ति। तस्मिन् सूत्रे महान् विचारः। किन्तु गोपी इत्यत्र गीस् प्रत्ययः कथम् आगच्छति, कस्यां स्थितौ आगच्छति, इदानीं विचारं कुर्मः। श्रोतव्यं। तर्हि भर्तृहरिः भगवान् भर्तृहरिः किं कथयति अत्र विषये। लिंगम लिंग परिज्ञाने सूत्रम प्रत्यय शासकम सोयम इति अभिसंबंधात् पुम शब्दोस्त्रभिधायिता इति पद्यं वर्तते। अयं श्लोकः। लिंगम लिंग परिज्ञाने सूत्रम प्रत्यय शासकम। लिंग परिज्ञाने तत्तत् प्रत्यय शासकम सूत्रम लिंगम प्रमाणम। यथा अजा इति, गोपा इति, अश्वा इति। अत्र लिंग परिज्ञाने अज शब्दात् स्त्रीत्वस्य ज्ञाने किं लिंगम किं प्रमाणम। अज शब्देन स्त्रीत्वम् इदानीं बुध्यते, तत्र किं लिंगम किं प्रमाणम इति जिज्ञासायां लिंग परिज्ञाने तत्तद टाप गीप विधायकम सूत्रम लिंगम प्रमाणम। यतो हि अज शब्दात् अजादितस्टाप सूत्रेण टाप प्रत्यय आगतः, अतः प्रत्यय शासकम सूत्रम अज शब्दस्य स्त्रीत्व परिज्ञाने सूत्रम एव लिंगम सूत्रस्य प्रमाणत्वम् इदानीम् आगतम् इति प्रथमायाः पंक्तेः आशयः। लिंगम प्रमाणम कुत्र प्रमाणम लिंग परिज्ञाने किं प्रमाणम प्रत्यय शासकम सूत्रम। तर्हि प्रत्यय विधायकम तत्तच्छु सूत्रम अजादितस्टाप इत्यादि सूत्रम लिंगस्य परिज्ञाने स्त्रीत्वस्य लिंगस्य परिज्ञाने लिंगम प्रमाणम। अग्रे कथयति सोयम इति अभिसंबंधात्। सोयम इति अभिसंबंधः। सोयम इत्याकारकः कश्चन अभिसंबंधः। अत्यन्तं तावत् तादात्म्यारोपः। यथा गोपोयम सोयम इत्याकारिका बुद्धिः कुत्र भवति। काचित् स्त्री, गोपस्य काचित् स्त्री, तत्र तस्य ज्ञानं भवति गोपोयम। आत्मानं गोपोयम इति जानाति। तत्र स्त्रीत्व विशिष्ट स्त्री पदार्थे तत्र तादात्म्यारोपः।
तर्हि तादात्म्यारोपः तर्हि पुंस्त्व स्त्रीतयोर्मध्ये कश्चन संसर्ग कश्चन भेदः नास्ति। अतः तादात्म्यारोपेण गोपनामकः कश्चित् पुरुषः तस्य स्त्री काचिद् वर्तते तो अनयोर्मध्ये तत्र भानं भवति गोपोऽयं स्त्रियाः भानं भवति स्त्री जानाति तस्य अहमेव गोपः। तर्हि एवं बुद्ध्या तादात्म्यारोपः तादात्म्यारोपेण तादात्म्यापन्नेन तर्हि पुरुषे जायमानः यः धर्मः गोपालन कर्तृत्व रूपः धर्मः सः धर्मः गोप्यां स्त्रियाम् आरोप्यते आरोपे कारणं सोयम् इति अभिसंबंधात् दाम्पत्य भाव संबंधेन तत्र तादात्म्यापन्ना सा स्त्री जाता। अहमपि अहम गोपोऽयम् अयम स्त्री पदार्थ गोपोयम इत्याकारक बुद्धिया तादात्म्यारोपः तादात्म्यारोपेण पुंसि वर्तमानं यत् गोपालन कर्तृत्वं तच्च कर्तृत्वं गोपी इत्यत्र आरोप्यते स्त्रियाम् आरोप्यते। यदि स्त्रियां गोपालन कर्तृत्वम् आरोपितं तर्हि तच्च गोपालन कर्तृत्वं स्त्रियां यद् आरोपितं तच्च मुख्यं नास्ति अपितु तत्तु आरोपितं लाक्षणिकम्। तर्हि इदानीं भवन्तः शृण्वन्तु गोपालन कर्तृत्वं कुत्र आसीत्? गोपे गोपपदार्थे पुरुषे गोपालन कर्तृत्व यतो हि पुरुषः एव गां पालयति सा च स्त्री गोपस्य स्त्रियः सत्वात् न कदाचिदपि गां पालयति न जानाति गोपालनं कथं करणीयं। यथा कस्यचित् पंडितस्य स्त्री यद्यपि संस्कृतं न जानाति न संस्कृतं कदाचिदपि तया श्रुतं तथापि पंडितानि इति व्यवहारः। तथैव कश्चित् गोपः गां पालयति तस्मिन् गोपे गोपालन कर्तृत्वं वास्तविकं वर्तते किन्तु तस्य स्त्री या अस्ति सा स्त्री गां कदाचिदपि न पालयति न जानाति। पितृगृहे पतिगृहेपि कुत्रचित् न जानाति गोपालनं कथं भवति किन्तु दाम्पत्यवशात् पुरुषे यः धर्मः आसीत् गोपालन कर्तृत्व रूपः धर्मः सः धर्मः इदानीं स्त्रियाम् आरोप्य तर्हि तैः एतस्मिन् विषये बहुधा तावत् प्रपञ्चितम् आसीत्। तैरुक्तं पुंयोगादाख्यायां सूत्रविषये यदा अहं तत्र पठन् आसम् अस्माकं गुरवः पंडित राम मनोहर मिश्र महाभागा महान्तः वैयाकरणाः तेषां समक्षं कश्चनपि वैयाकरणः तत्र स्थातुं नैव शक्नोति। एवं भूताः परिष्कार संपन्नाः ज्ञान संपन्नाः गुरवः आसन् तैः किम् अध्यापितं तर्हि तैरुक्तं पुंयोगादाख्यायामिति सूत्रं पुंजोगात् इत्यत्र षष्ठी तत्पुरुष समासः पुंसः योगः पुंजोगः तस्मात् पुंजोगात्। आख्या शब्दस्य अर्थः वाचकः आख्यायाम इत्यत्र या सप्तमी सा पंचम्यर्थे तर्हि अर्थः आख्यायाम इत्यस्य अर्थः वाचकात्। किं वाचकात् अर्थात् पुंजोगात् पुरुष संसर्गात् पुंसः योगात् दाम्पत्य रूप पुरुष संसर्गात् वाचकात् आरोपित प्रवृत्ति निमित्त तदाश्रय रूपस्य अर्थस्य वाचकात्। तर्हि आरोपित प्रवृत्ति निमित्तं गोपालन कर्तृत्वभूतं यत् तदाश्रयः यः अर्थः द्रव्य पदार्थः तदर्थवाचकं यः शब्दः गोप इत्याकारकः शब्दः गोपी इत्याकारकः शब्दः तस्मात् शब्दात् गीस् भवति अतः गीस् प्रत्यये जाते गोपी इति सिद्ध्यति। अतएव पुंजोगात् पुरुष संसर्गात् सोयम इति अभिसंबंधात् तस्य व्याख्यानम् आसीत् दाम्पत्य संसर्गात् इदानीं स्त्री अनुभवति गोपोयम इति तादात्म्यारोपेण आरोपित तादात्म्यबोधेन गोपालन कर्तृत्वम् आरोपितं तस्मात् आरोपित प्रवृत्ति निमित्त तदाश्रय वाचकात् प्रातिपदिकात् गीप् भवति अतः गोपी इति रूपं सिद्धं भवति। एवञ्च
स्वादि प्रकृति ही या गोपी शब्द वर्तते तत्र प्रवृत्ति निमित्तम आरोपितम अनारोपितं नास्ति। यदि अनारोपित प्रवृत्ति निमित्तमेव प्रातिपदिकार्थ पदेन सर्वत्र गृह्यते तदा गोपी इत्यत्र प्रथमा नैव आगमिष्यति। अतः नागेश भट्टः कथयति पुंयोगातिथि हेतुना अयं गोपी शब्दः गोपालन कर्तृत्व विशिष्टः, अयं गोपी पदार्थः गोपालन कर्तृत्व विशिष्टः पुंजोगात् इति हेतुः। तर्हि अनेन हेतुना पुंजोगात् इति हेतुना गोप्यां गोपालन कर्तृत्वं साध्यते। तर्हि इयं गोपी या गोपी पदार्थः अयं तत्र गोपालन कर्तृत्व विशिष्टः पुंजोगात् इति हेतुना गोप्यां गोपालन कर्तृत्वम् आरोप्य प्रथमायाः साधनं क्रियते। अतएव नागेश भट्टः कथयति लिंगग्रहण सामर्थ्यात् प्रवृत्ति निमित्त तदाश्रय पदेन यद्गृह्यते तत्र आरोपितमपि प्रवृत्ति निमित्तं तस्मिन् आश्रये अंगीक्रियते, अनारोपितमपि प्रवृत्ति निमित्तं कस्मिंश्चित् आश्रये अंगीक्रियते। यदि कश्चन आश्रयः आरोपित प्रवृत्ति निमित्तवान् तदपि प्रातिपदिकार्थेन गृहीतव्यः, यदि कश्चन आश्रयः अनारोपित प्रवृत्ति निमित्तवान् सोपि गृहीतव्यः। अतः उभयत्र प्रथमा भवति। तत्र उच्चैः नीचैः इत्यत्रापि अनारोपित स्थले भी प्रथमा प्रातिपदिकार्थे सिद्धा, गोपी इत्यत्रापि आरोपित प्रवृत्ति निमित्त तदाश्रयीभूतः यः अर्थः तद्वाचिका या गोपी शब्दः तत्रापि प्रथमा सिद्धा न क्षतिः। अतएव नागेश भट्टः लिखति अतएव सर्व उभय साधारण आरोपितानारोपित उभय साधारण प्रवृत्ति निमित्त तदाश्रय रूपस्य प्रातिपदिकार्थस्य ग्रहणादेव गोपी इत्यादौ स्वादि प्रकृतेः लाक्षणिकत्वेपि न क्षतिः। यतो हि स्वादि प्रकृतिः या गोपी वर्तते सा गोपी लाक्षणिकी प्रकृतिः, तत्र लक्षणया गोपालन कर्तृत्वं गोप्यां वर्तते। अतः गोपी शब्दस्य तत्र लक्षणा स्थिति आरोपात् एतावता लाक्षणिकत्वेपि न क्षतिः, तत्रापि प्रथमा सिद्धा भवति इति नागेशेन एवं उक्तम। तर्हि नागेश भट्टः इदानीं प्रातिपदिकार्थ पदेन पक्षद्वयम् उपस्थापितम्। आरोपित प्रवृत्ति निमित्त तदाश्रयः एकः, अनारोपित प्रवृत्ति निमित्त तदाश्रयश्च एकः, उभयत्रापि प्रथमा सिद्धिः। एवञ्च गोपी इति एकस्य उदाहरणम्, उच्चैः नीचैः इति अपरस्य उदाहरणम्, एतत् सर्वं सिद्धम्। अग्रे नागेशः किं कथयितुम् इदानीं प्रभवति। सः कथयति अतएव लिंगग्रहणं सार्थकम्। अतएव इत्यस्य अर्थः प्रवृत्ति निमित्त तदाश्रय भूतस्य प्रातिपदिकार्थस्य अत्र सूत्रे अंगीकारादेव। यतः अस्मिन् सूत्रे एवं भूतः प्रातिपदिकार्थः अंगीक्रियते अतएव प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे सूत्रे इत्यस्मिन् सूत्रे लिंगग्रहणं सार्थकं भवति। यदि प्रवृत्ति निमित्त तदाश्रय मात्रस्य ग्रहणं न स्यात्, स्वार्था द्रव्य लिंग संख्या या लिंग युक्तस्य कस्यचित् प्रातिपदिकार्थस्य ग्रहणं स्यात् तदा अत्र सूत्रे लिंगग्रहणं सर्वथा व्यर्थं स्यात्। अतः लिंगग्रहण सामर्थ्यात् तत्र एवं भूतः प्रातिपदिकार्थः गृहीतः। अतएव महाभाष्ये उक्तं, महाभाष्य टीकायां नागेशेन उक्तम् अन्वय व्यतिरेकाभ्यां यस्य प्रातिपदिकस्य अर्थः अवधारितः असौ प्रातिपदिकार्थः लिंगग्रहण सामर्थ्यात् अंगीकर्तव्यः तदैव लिंगग्रहणस्य सार्थक्यम्। अतएव कथयति अतएव लिंगग्रहणस्य सार्थक्यम् अन्यथा यदि एवं भूतः प्रातिपदिकार्थः प्रवृत्ति निमित्त तदाश्रय स्वरूप प्रातिपदिकार्थः नांगीक्रियते तदा कथयति समोर नपुंसकाद इति शास्त्र प्रामाण्येन लिंगस्यापि प्रातिपदिकार्थतया तद्वैयर्थ्यं स्पष्टमेव। तर्हि इदानीं श्रोतव्यं लिंगं प्रातिपदिकार्थः अत्र का वाचोजुक्तिः। यदि भवन्तः पृच्छन्ति चेत् कि लिंगं प्रातिपदिकार्थः अस्ति इत्यत्र का वाचोजुक्तिः। लिंगं प्रातिपदिकार्थेव नास्ति। यदि प्रातिपदिकार्थः एव नास्ति तर्हि प्रातिपदिकार्थ कुक्षि प्रविष्टस्य कथैव नास्ति। यदि कथा एव नास्ति तदा लिंगग्रहणं व्यर्थम् इति कथनं सर्वथा निर्बीजं, सर्वथा व्यर्थं निर्बीजं। यतो हि लिंगं न प्रातिपदिकार्थः। तर्हि लिंगं यदि प्रातिपदिकार्थः स्यात् प्रथमं लिंगस्य प्रातिपदिकार्थत्वं साधनीयं। यदि लिंगस्य प्रातिपदिकार्थत्वं सिद्धं तदैव लिंगग्रहणं प्रातिपदिकार्थ कुक्षि प्रविष्टं भविष्यति। एवञ्च तदा लिंगग्रहणस्य वैयर्थ्यम् आगमिष्यति। प्रथमं लिंगस्य प्रातिपदिकार्थत्वं साधनीयं। यथा द्रव्यस्य यथा जातेः द्रव्यस्य तथैव लिंगस्यापि।
स्वार्थ द्रव्य लिंग तरी स्वार्थम जाते ही स्त्री विषयोदयोपधात इति सूत्र प्रामाण्य स्वार्थस्य प्रातिपदिकार्थत्वम् द्रव्यम प्रातिपदिकार्था स्वरूपाणाम एक से एक विभक्त सूत्र प्रामाण्यात् लिंगम प्रातिपदिकार्था इत्यत्र किं प्रमाणम् तरी लिंगस्य प्रातिपदिकार्थत्वं साधयितुम् इदानीं प्रमाणम् उपन्यस्यति नागेशः स्वमोर नपुंसकात् इति सूत्र प्रामाण्येन स्वमोर नपुंसकात् इति सूत्रस्य कः अर्थः जेन अर्थेन लिंगस्य प्रातिपदिकार्थत्वं सिद्धम् स्वमोर नपुंसकात् नपुंसकात् इत्यस्य अर्थः कः स्वमोर लुक् स्यात् नपुंसकात् तर्हि नपुंसकत्व रूपार्थवाचकात् प्रातिपदिकात् विहितयोः स्वमोर लुक् स्यात् नपुंसकत्व रूप अर्थवाचकात् तर्हि वाचकता वृत्ति संबंधेन नपुंसकत्वं प्रातिपदिके शब्दे तिष्ठति यदि प्रातिपदिकस्य नपुंसकत्वम् अर्थः न स्यात् तर्हि वृत्ति संबंधेन नपुंसकत्व रूपः अर्थः शब्दे कथं तिष्ठेत यः अर्थः यस्य भवति यस्य शब्दस्य यः अर्थः सः अर्थः वृत्ति संबंधेन तस्मिन् शब्दे तिष्ठति यदि ज्ञान शब्दस्य यदि मधु शब्दस्य यदि पयस् शब्दस्य नपुंसकत्वम् अर्थः न स्यात् तर्हि नपुंसकत्वं वृत्ति संबंधेन वाच्यवाचक भाव संसर्गेण बोधजनकता संसर्गेण वा तत्र पयस् शब्दे किंच मधु शब्दे कथम नपुंसकत्वं तिष्ठेत यतोहि यः अर्थः यस्य शब्दस्य सः अर्थः वाच्यवाचक भाव तिष्ठति अतः नपुंसकात् स्वमोर लुक् स्यात् नपुंसकात् नपुंसकत्व विशिष्ट वाचकात् प्रातिपदिकात् विहितयोः समोर लुक् स्यात् तर्हि नपुंसकत्व वाचकं तर्हि वाचकता संबंधेन तत्र नपुंसकत्व वाचकता शक्ति ही वर्तते अतः शक्ति संबंधेन नपुंसकः यस्मिन् शब्दे तस्मात् शब्दात् जायमानस्य सूत्र सूत्रार्थ प्रामाण्येन अत्र नपुंसकलिंगस्य लिंगस्य प्रातिपदिकार्थत्वं सुतरां सिद्धम् तर्हि यदि प्रसिद्धः प्रातिपदिक पदजन्य शक्ति विषयत्वभूतस्य अर्थस्य यदि ग्रहणं क्रियते तर्हि लिंगं प्रातिपदिकार्थ कुक्षिप् प्रविष्टं यदि प्रविष्टं चेत् तदा अतएव लिंग सति एवं भूतं प्रातिपदिकार्थं ज्ञापयति अतः अन्यथा यदि लिंगस्य प्रातिपदिकार्थत्वं नांगीक्रियते तदा स्वमोर नपुंसकात् इत्यस्मिन् सूत्रे लिंगस्यापि प्रातिपदिकार्थतया लिंगम प्रातिपदिकार्थः इति सिद्धम् एतत् सूत्र प्रामाण्येन लिंगस्य प्रातिपदिकार्थतया प्रातिपदिकार्थ लिंग परिमाण वचनमात्रे इत्यस्मिन् सूत्रे लिंगग्रहणं सर्वथा वैयर्थं स्यात् यदि प्रवृत्ति निमित्त तदाश्रय इत्यस्य अनंगीकारे अन्यथा इत्यस्य अर्थः प्रवृत्ति निमित्त तदाश्रय भूतस्य प्रातिपदिकार्थस्य अस्वीकारे स्वमोर नपुंसकात् सूत्रार्थ प्रामाण्येन नपुंसकत्व रूपस्य अर्थस्य प्रातिपदिकार्थतया प्रातिपदिकार्थ कुक्षिप् प्रविष्टतया तत्र सूत्रे लिंगग्रहणं व्यर्थं स्यात् यदि एवं पारिभाषिकं प्रातिपदिकार्थं न तावद् स्वीकर्तव्यं भवति अतः पारिभाषिक प्रातिपदिकार्थ स्वीकरणे इदमेव लिंगग्रहणं मानम् अस्ति अतएव नागेश भट्टः कथयति अन्यथा समोर नपुंसकात् इत्यादि शास्त्र प्रामाण्येन लिंगस्यापि प्रातिपदिकार्थतया तद्वैयर्थ्यं लिंगग्रहणस्य वैयर्थ्यं स्पष्टम् एतावता लिंगस्य नपुंसकत्वस्य प्रातिपदिकवाच्यत्वं सुतरां सिद्धम् इदानीम् अतएव अग्रे कथयति पुनः शेखरे अतएव इत्यस्य अर्थः लिंगस्य प्रातिपदिकार्थत्वादेव लिंगं प्रातिपदिकार्थः इति अंगीकारादेव स्वयमेव स्त्रियाम् इति सूत्रे स्त्रीत्वे द्योत्ये इति अर्थः भाष्यकृता कृतः स्त्रीत्वे द्योत्ये स्त्री न स्यात् तावादि प्रत्ययस्य स्यात् तदा स्त्रीत्वे द्योत्ये इति अर्थः कथं स्यात् एतस्मात् प्रातिपदिकात् स्त्रीत्वे वाच्ये स्त्रीत्वस्य वाच्यत्वेन विभागादिः स्यात् भाष्यकारः ब्रूयात्
अतः निश्चितम इदम जातम यदि अजादितस्ताप इत्यस्मिन् इत्यादिषु सूत्रेषु स्वयमेव तत्र भवति अर्थः स्त्रीत्वे द्वित्वे टाप स्यात् तर्हि स्त्रीत्वं केवलं टावादि प्रत्ययः स्त्रीत्यं द्योतयति द्योत्यम वर्तते वाच्यम कस्य प्रातिपदिकस्य अतः लिंगम प्रातिपदिकवाच्यम टावादि प्रत्ययेन द्योत्यम न टावादि प्रत्ययेन लिंगस्य वाच्यत्वं प्रातिपदिकस्य अतः लिंगस्य प्रातिपदिकार्थत्वं सिद्धं प्रातिपदिकार्थ कुक्षिप् प्रविष्टं ते तस्मात् यदि एवं भूत प्रातिपदिकार्थः तदा लिंगग्रहणस्य वैयर्थ्यं सुस्पष्टमेव अतः लिंगग्रहण सामर्थ्यात् प्रवृत्ति निमित्त तदाश्रयभूतः प्रातिपदिकार्थः अवश्यम् अभ्युपेयः। अग्रे लिखति स्त्रियामिति सूत्रे स्त्रीत्वे द्वित्वे इत्यर्थः भाष्ये सिद्धान्तितः तर्हि इति अर्थः भाष्ये तावत् सिद्धान्तितं वर्तते तर्हि अयम् अस्य सिद्धान्तस्य हानिः स्यात् अतः लिंगस्य तावत् प्रातिपदिकार्थत्वं तत्र भाष्यकृतापि अङ्गीकृतं तस्मात् एवं भूतः प्रातिपदिकार्थः गृहीतव्यः। किंच अग्रे कथयति स्वयमेव नागेशभट्टः यदि लिंगस्य प्रातिपदिकार्थत्वम् अङ्गीक्रियते दोषः इदानीं लिंगस्य प्रातिपदिकार्थत्वं प्रातिपदिकस्य लिंगं प्रातिपदिकार्थः लिंगं प्रातिपदिकस्य अर्थः एतत् साधय लिंगस्य प्रातिपदिकार्थत्वे दोषम् उद्भावयति सः कथयति तस्माक्षसो नः पुंसि इति सूत्रम् तर्हि तस्माक्षसो नः पुंसि इति सूत्रम् इत्यस्य अर्थः कः इत्यस्य अर्थः वर्ण दीर्घात् परस्य पुंसि इति सप्तमी वर्तते पुंसि विद्यमानस्य यतो हि सप्तमी यदि या कांचित् क्रिया अंतना सप्तमी कथम ताव सिद्धा भविष्यति अतः पूर्व सवर्ण दीर्घात् परस्य पुंसि विद्यमानस्य ससः सस्य नकारः तर्हि पुंसि विद्यमानस्य पुंस रूपस्य अर्थस्य विद्यमानता सस प्रत्यय तर्हि सस प्रत्यय वाच्यमेव पुंस्त्वं तर्हि कथं श्रीमता उक्तं प्रकृति वाच्यत्वं पुंस्तु प्रकृतिवाच्यं पुंस्त्वं प्रातिपदिकवाच्यं पुंस्त्वं नास्ति इदानीम् एत एवं भूते अर्थे एवं भूतार्थः सिद्धांत कौमुद्यादि ग्रंथेषु स्वीकृतः यद् पूर्वसवर्ण दीर्घात् परस्य पुंसि विद्यमानस्य सस प्रत्ययस्य अवयवस्य सस्य सकारस्य नकारो भवति समानपदे तर्हि नकारो भवति तर्हि पुंसि विद्यमानस्य सस्य नत्वं भवति तर्हि पुंसि विद्यमानता कुत्र पुंसि विद्यमानता सस् प्रत्यय तर्हि प्रत्ययवाच्यत्वम् आगतं भवद्भिः प्रकृतिवाच्यत्वं पुंस्त्वस्य लिंगस्य अङ्गीक्रियते इदानीं प्रत्ययवाच्यत्वम् आगतं तर्हि भवता सह अस्य ग्रन्थस्य विरोधः मूलग्रन्थस्य विरोधः एवं भूतं विरोधम् उद्भावयति तादृशं विरोधम् उद्भाव्य इदानीम् उत्तरं ददाति नागेशभट्टः यत् तस्माक्षसो नः पुंसि इति सूत्रस्य अयम् अर्थः नास्ति येन विरोधः आगच्छेत पुंसि विद्यमानस्य ससासस्य नत्वम् एवम् अर्थः तस्माक्षसो नः पुंसि इत्यस्य अर्थः अस्त्येव नहीं कः अर्थः तदा कथयति नागेशभट्टः तस्माक्षसो नः पुंसि इत्यत्र पुंसि इत्यत्र या सप्तमी वर्तते सा सप्तमी पंचम्यर्थे सप्तमी यदि पंचम्यर्थे सप्तमी तर्हि पुंसि इत्यस्य अर्थः पुंसः पुंसः इत्यस्य अर्थः पुंवाचकात् शब्दात् पुंवाचकात् शब्दात् विहितस्य सस्य ससः सस्य नत्वं भवति तर्हि पूर्वसवर्ण दीर्घात् परस्य पुंवाचकात् शब्दाद् विहितस्य ससः सस्य नत्वं यदि एवं अर्थः क्रियते तर्हि पुंवाचकात् शब्दात् तर्हि पुंवाचिका प्रकृतिः जत्र सस् प्रत्ययस्य प्रकृतिः पुंवाचिका तत्रैव नकारः अतएव मतिः इत्यत्र सूत्रं न प्रवर्तते यतो हि मति शब्दात् या सस् विभक्तिः आगच्छति सा प्रकृतिः मति इत्याकारिका या सस् प्रत्ययस्य प्रकृतिः सा पुंवाचिका नास्ति अतः पुंवाचकं यत्र
सस् प्रत्ययस्य प्रकृतिः यत्र पुंवाचिका पुंवाचकं यत्र प्रातिपदिकं भवति यस् एवं भूतात् प्रातिपदिकात् यदा सस् प्रत्ययः आगच्छति तदैव तस्य अवयवस्य सस्य नकारो भवति। अतः यदि पुंसि विद्यमानस्य ससः नत्वम् अर्थः क्रियते तदा प्रत्ययवाच्यत्वम् आगमिष्यति। अतः एवम् अर्थः न कर्तव्यः अपितु पंचम्यर्थे तावत् सप्तमी वर्तते। अतः पुंसः पुंसि इत्यस्य अर्थः पुंसः पुंसः इत्यस्य अर्थः पुंवाचकात् पुंवाचकात् शब्दाद् विहितस्य ससः सस्य नत्वं भवति। स च पूर्वसवर्ण दीर्घात् परस्य एवं भूते अर्थे जाकृते सति प्रत्ययवाच्यत्वं लिंगस्य नागतं प्रकृतिवाच्यत्वम् एव आगतम्। अतः लिंगस्य प्रकृतिवाच्यत्वं सिद्धम् एतावता लिंगग्रहणं वैयर्थं लिंगग्रहणस्य वैयर्थ्यं स्वतरामेव सिद्धं तद् सामर्थ्यात् प्रवृत्तिनिमित्त तदाश्रयभूतः प्रातिपदिकार्थः गृहीतव्यः न क्षतिः इति अतएव लिखति। तस्माक्षसो नः पुंसि इत्यत्र पुंसि इत्यस्य पुं शब्दस्य प्रकृतित्वे अर्थः शेखरः द्रष्टव्यः। अत्यन्तं सूक्ष्म बुद्ध्या लिखति। पुंसि इत्यस्य पुं शब्दस्य प्रकृतित्वे अर्थः अर्थात पुंसि इत्यस्य अर्थः पुं शब्दस्य प्रकृतित्वे अर्थात पुंसि प्रकृतित्वे पुं शब्दस्य प्रकृतित्वे सति यदि ससः ससः सकारः भवति तत्रैव नकारः। अतएव पुंसि शब्दस्य प्रकृतित्वे इति इयं पंक्तिः। किन्तु यदा तस्माक्षसो न पुंसि इति सूत्रस्थं शेखरं तत्र अस्माभिः तत्र वयं पाठयामः तदा तत्र लिखितं वर्तते तस्माक्षसो नः पुंसि तत्र पुंसिति पंचम्यर्थे सप्तमी। यदि पंचम्यर्थे तदा पुंवाचकात् प्रकृते पुंवाचकात् प्रातिपदिकाद् वा ससः सस्य नत्वम् एवं अर्थे कृते तत्र प्रकृतिवाच्यत्वं सुतरां सिद्धं। तस्यैव अयम् अभिप्रायः पुंसि शब्दस्य पुं शब्दस्य प्रकृतित्वे एव इत्यर्थः। तर्हि आगतमेव अर्थः। इदानीं पुनः सुतरां सिद्धं लिंगग्रहणस्य प्रकृतिवाच्यत्वं साधितं। लिंगग्रहणस्य प्रकृतिवाच्यत्वं संसाध्य लिंगग्रहणस्य वैयर्थ्यम उपपादितं। तद लिंगग्रहणस्य वैयर्थोपपादन द्वारा प्रवृत्त निमित्त तदाश्रयभूत प्रातिपदिकार्थ अंगीकृतः। स च प्रवृत्त निमित्त तदाश्रयभूत प्रातिपदिकार्थ द्विविधा आरोपितः अनारोपितश्च उभय साधारणम् अत्र प्रातिपदिकार्थ स्वरूपं ग्राह्यम् इति नागेशस्य तात्पर्यम् इति सर्वं विचार्य इदानीं पुनः प्रश्नम् उपस्थापयति नागेशभट्टः। श्रूयताम्। नागेशः कथयति यदि प्रातिपदिकार्थे प्रथमा अस्तूनां प्रातिपदिकार्थः प्रवृत्तिनिमित्त तदाश्रयो वा नीतोपस्थितको वा प्रातिपदिकार्थः सत्ता वा अस्तु कश्चनपि अर्थः प्रातिपदिकार्थपदेन पारिभाषिकः गृहीतव्यः तर्हि क्षतिर्नास्ति। किन्तु प्रश्नः वर्तते यदि प्रवृत्तिनिमित्त तदाश्रयः अंगीकृते तत्रापि प्रश्नः नीतोपस्थितकः क्रियते तत्रापि अयं प्रश्नः प्रातिपदिकार्थः सत्ता इति गृह्यते तत्रापि प्रश्नः। तर्हि प्रश्नः कीदृशः प्रातिपदिकार्थे प्रथमा तर्हि प्रथमायाः अर्थः प्रातिपदिकार्थः यतोहि यस्मिन् अर्थे या विभक्तिः तस्या विभक्तेः स एव अर्थः। यदि कर्मणि यदि द्वितीया वाच्यः प्रत्ययः अमादि प्रत्ययः कर्मणि आगच्छति कर्म अर्थे आगच्छति तर्हि द्वितीयायाः कर्मत्वमर्थः कर्मार्थो वा तथैव प्रातिपदिकार्थे प्रथमा तर्हि प्रथमायाः प्रातिपदिकार्थः अर्थः। तर्हि इदानीं प्रातिपदिकार्थे प्रथमा इति कथनेन तर्हि सच प्रातिपदिकार्थः प्रकृत्या प्रातिपदिकेन आगच्छति। यथा घट शब्देन घट घटत्वं पुंस्त्वं सर्वम् आगच्छति नीतोपस्थिति प्रातिपदिकार्थ स्वीकर्तॄणां मते। तर्हि घट घटत्वं नवीनानां मते उच्चैः इत्यत्र उच्चैः पदार्थः आगच्छति। तर्हि एवं भूतः प्रातिपदिकार्थः प्रातिपदिकेन आगच्छति। तमेव तादृशं प्रातिपदिकार्थं प्रथमा अनुवदति न प्रथमायाः सः अर्थः वाचकरूपेण तिष्ठति केवलं प्रथमा अनुवादिका विभक्तिः। प्रातिपदिकार्थस्तु प्रकृत्या आगच्छति प्रातिपदिकेन आगच्छति इति प्रातिपदिकार्थे प्रथमा वादिनां मतं। किन्तु विरोधः कथं वार्तिककारः अत्र कथयति अभिहिते प्रथमा अभिहिते प्रथमा इत्यस्य अर्थः अन्येन केनचित् प्रत्ययेन अभिहिते अर्थे प्रथमा आगच्छति। अभिहिते कारके यदि कारकं
केनचित प्रत्ययेन अभीतम वर्तते तादृशे अभीते कारके प्रथमा आगच्छति। यदि अभीते कारके प्रथमा आगच्छति तर्हि प्रथमायाः कारकवाच्यत्वम् आगतम्। अभीतं यत् कारकं तत् कारकं प्रथमायाः अर्थः। तर्हि वार्तिककाराणां मते प्रथमायाः कारकवाच्यत्वं प्रथमा प्रथमा वाच्यम कारकम वार्तिककाराणां मते। सूत्रकाराणां मते नागेश प्रभृतीनां सर्वेषाम् आचार्याणां मते तर्हि कारकवाच्यत्वं प्रथमायाः नास्ति। प्रथमा तावत् प्रातिपदिकार्थानुवादिका, अतः वार्तिकसूत्रकारयोर्मध्ये परस्परं विरोधः। एतस्य विरोधस्य वारणं कथं करणीयम् एतत् सर्वं बुद्धीकृत्य इदानीं वारणं करोति। दूषणस्य वारणम् इदानीं ग्रन्थः द्रष्टव्यः कथं वारणं करोति। सः कथयति विरोधः कथमस्ति। विरोधः अस्ति पुनः विरोधस्य उद्भावनं पुनः क्रियते। अभीते प्रथमा इत्यस्य अर्थः, अभीते प्रथमा इत्यस्य वार्तिककाराणां मते अर्थः अभीतकारके प्रथमा। तर्हि प्रथमाया अर्थः कः? अभीतकारकम्। प्रातिपदिकार्थे प्रथमा इत्यस्मिन् अर्थे प्रथमाया अर्थः प्रातिपदिकार्थः। तर्हि उभयोर्मध्ये विरोधः। तं विरोधम् इदानीं परिहरति। लिखति अभीते प्रथमा इति वार्तिकस्य तत्तत् प्रातिपदिकार्थगत कारक शक्तौ अन्येन अभिहितायां स्वार्थे माने प्रातिपदिकार्थे प्रातिपदिकात् प्रथमा इति न वार्तिककारेण सह विरोधः। तर्हि वार्तिककारेण सह विरोधः आसीत्, इदानीं विरोधः न इति वारणं कृतं। तर्हि अभीते प्रथमा इति वार्तिकस्य नागेशा कथं भूतं कीदृशम् अर्थं करोति जेन एतादृश अर्थकरणेन विरोधवारणं भवति। इदानीम् अर्थः नागेशेन लिख्यते यथा तत्तत् प्रातिपदिकार्थगत कारकशक्तौ अन्येन अभिहिताया यथा क्रियते कटः। क्रियते कटः इत्यत्र तत्तत् कट इत्याकारक प्रातिपदिकार्थगत कारकशक्तिः कर्मत्वशक्तिः क्रियते इति तेन प्रत्ययेन अभिहितायां। क्रियते इत्यत्र यः ते प्रत्ययः तंग प्रत्ययः तेन प्रत्ययेन कटवृत्ति तत्तत् प्रातिपदिकार्थ कट इत्याकारक प्रातिपदिकार्थगत कर्मत्व शक्तौ अभिहितायाम्। अभिहितायां सत्यां प्रथमा स्वार्थे कस्मिन् अर्थे? प्रातिपदिकार्थे। अयमेव अर्थः अभीते प्रथमा इत्यस्य। तर्हि वार्तिककाराणां मते भी प्रातिपदिकार्थे प्रथमा आगता, सूत्रकाराणां मते प्रातिपदिकार्थे प्रथमा आसीदेव, अतः न विरोधः। यदि वार्तिककारस्य अभीते प्रथमा इति वार्तिकस्य अयम् अर्थः स्यात् अभीते कारके प्रथमा, यदि अयम् अर्थः स्यात् तदा विरोधः आगच्छेत्। क्यों? यतोहि कारके प्रथमा वार्तिककारः स्वीकरोति, प्रातिपदिकार्थे प्रथमा सूत्रकारः स्वीकरोति, विरोधः स्यात्। किंतु अभीते कारके प्रथमा इति वार्तिकस्य अर्थः नास्ति। तत्तत् प्रातिपदिकार्थगत कारक शक्तौ अन्येन अभिहितायां सत्यां स्वार्थे माने प्रातिपदिकार्थे प्रथमा प्रातिपदिकात् एवं भूत अर्थः वार्तिकस्य यदा क्रियते तदा वार्तिककार सूत्रकारयोर्मध्ये कश्चन विरोधः नास्ति। अतएव लिखति अभीते प्रथमा इति वार्तिकस्य तत्तत् प्रातिपदिकार्थगत कारक शक्तौ अन्येन मने क्रियते कटः इत्यत्र ते प्रत्ययेन अभिहितायां कारक शक्तौ मने कर्मत्व रूपस्य अर्थस्य अभीते सति कर्मत्व रूपायाः शक्तेः अभिहितायां स्वार्थे प्रातिपदिकार्थे प्रातिपदिकात् प्रथमा इत्यर्थे कृते न विरोधः सूत्रकारस्य वार्तिककारेण सह। एतेन एतादृश अभीते प्रथमा इति वार्तिकस्य एतादृश अर्थांगीकारेण तन्नये वार्तिकर्णये कारकस्य प्रत्यार्थत्वम। जो कहते थे कि वार्तिककार के मत में प्रथमा का अर्थ कारक है और सूत्रकार के मत में प्रथमा का अर्थ कारक नहीं है, प्रातिपदिकार्थ है, ये कहने वाले अपास्त हो गए।
क्योंकि हमने ऐसा वार्तिक का अर्थ कर दिया, हिंदी भाषायां वदामि, ऐसा हमने वार्तिक का अर्थ कर दिया कि तत्तत् प्रातिपदिक गत प्रातिपदिकार्थ शक्तौ, माने तत्तत् प्रातिपदिक वाच्य जो कर्मत्वादि शक्ति है वो किसी प्रत्यय से यदि उक्त हो जाती है तो वो प्रातिपदिकार्थ बन जाता है। तो उक्त स्थल में सर्वत्र प्रातिपदिकार्थ में ही प्रथमा है, इसलिए प्रातिपदिकार्थे प्रथमा वार्तिककार का मत में भी आता है, सूत्रकार के मत में भी आता है। अतः उभयोर मध्ये न कश्चन विरोधा, अतः एवं वदन्ति स्म जेते अपास्ता तन्नये ग्रंथा इदानीं द्रष्टव्यः। एतेन तन्नये, तन्नये इत्यस्य वार्तिक नये कारकस्य प्रत्यार्थत्वम् अभीते कारके प्रथमा यदि एवं भूतः वार्तिकस्य अर्थः स्यात् तदा कारकस्य प्रत्यार्थत्वं प्रथमावाच्यत्वं स्यात्। तौ मने सूत्रकाराणां मते तन्न कारकस्य प्रातिपदिकार्थत्वं न इति विरोधः आसीत्, किन्तु एवं भूतार्थास्माभिः नाङ्गीक्रियते अभीते कारके प्रथमा। अभी तु तत्तत् प्रातिपदिकार्थगत कारक शक्तौ अन्येन केनचित् प्रत्ययेन अभीता प्रातिपदिकार्थे प्रथमा प्रातिपदिकात् एवं भूतार्था वार्तिकस्य यदा अंगीक्रियते तदा सूत्रकार मते भी प्रातिपदिकार्थे प्रथमा वार्तिककार मते भी प्रातिपदिकार्थे प्रथमा न कुत्रचित् उभयत्र विरोधः। अतः वार्तिककारेण सह सूत्रकारस्य विरोधः नास्ति। एवं रीत्या नागेश भट्टेन वार्तिककारस्य मतम् उपस्थाप्य विरोधः इदानीं परिहृतः। तर्हि इदानीं समयः अपि तावत् समाप्तेव, अतः अत्रैव सर्वान् प्रणम्य आचार्यान् ये केचन श्रोतारः अत्र सन्ति विद्वांसः मन्येऽहं भवन्तः सर्वे सन्तुष्टाः भविष्यन्ति। यथा परिश्रमं यथा आचरणेन अस्माभिः सर्वं तावत् प्रतिपादितं, मज्जीवने संस्कृतशास्त्राणां संरक्षणमेव संकल्पभूतम एवं मज्जीवने अस्ति। अतएव सर्वं तावद् परित्यज्य अन्यत् किमपि कार्यम् अत्र बहु कार्यं वर्तते इदानीं, तथापि तत्सर्वं परित्यज्य सायंकाले आराधना रूपेण इदं कार्यम् अस्माभिः क्रियते, न अध्यापन रूपेण कार्यं क्रियते। अध्यापनं तावत् बहु कृतं मया, 25 वर्षाणि मया अध्यापने यापितानि। अतः तत्र अध्यापनाय ज्ञानाय एतत् न क्रियते, अपितु केवलम् अनुष्ठानभूतेन इदं मदीयम् अनुष्ठानम्। यतोहि काश्यां भगवता विश्वनाथेन एकम् उत्तरदायित्वं मह्यं दत्तं शास्त्र संरक्षणम्। अतएव तादृशम् उत्तरदायित्वम् अंगीकृत्य तत्र शास्त्र संरक्षणम् अस्माभिः क्रियते। मध्याह्नेपि बहूनां विदुषां तत्र फोन माध्यमेन तत्र व्याख्यानम् अस्माभिः अध्यापनं वा क्रियते। अतः ये केचन अपि एवं भूताः आगच्छन्ति इदानीं फोन माध्यमेन सर्वेषां विदुषाम् उत्तरं दीयते यथा बुद्ध्या, किञ्च यत् किमपि कार्यं शास्त्रस्य क्रियते। अतः इदं मदीयम् अनुष्ठानम्। अत्रैव सर्वान् प्रणम्य अहं स्वीयं तावद् व्याख्यानं समापयामि। नमस्करोमि। धन्यवादः।